विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम ओम अत्र प्रविष्टानाम् अनेकत्वमस्ति इति हेतोः पूर्वपक्षी आक्षेपकः ब्रूते आत्मनः अन्ते प्रवेशकस्य आत्मनोपि अनेकत्वं मन्तव्यम् इति तं समाधत्ते तम सिद्धांति समाधत्ते न एको देवो बहुधा निविष्टः सम्मिति मूलमंत्रे नास्ति। अत्र यद्यपि भाष्यकारैः उदाहृतः मूले नास्ति। सो एको देवो बहुधा निविष्टः इति अनन्तरम् एकस्सन् बहुधा विचारः एव विचारः पाठ एव समीचीनः पाठः। कुत इति चेत् मूले तैत्तरीय आरण्यके भट्टभास्करे ओ तत् किमन्यत् सायणस्य द्रष्टव्यमासीत्, सायणाचार्यस्यापि द्रष्टव्यमासीत्। अस्तु अदु स्वविचारः एव युज्यते। चचार इति यद्यपि आनन्दगिरिणा उक्तं तत् विसर्गरहितपाठं गृहीत्वा चचार इति अर्थः कृतः, किन्तु मूले आरण्यके भट्टभास्करपाठः विचारः एव अस्ति। अस्तु अत एव अस्माभिः ಏನದು विसर्गान्तपाठः एव ग्राह्यः, अस्माभिः विसर्गान्तपाठः एव गृहीतः। अनन्तरं त्वमेकोऽसि बहूननु प्रविष्टः त्वम् एकः सि अत्र आरण्यकेषु ब्राह्मणेषु क्वचित् संहितासु वेदान्तभावाः तत्र दृश्यन्ते। पश्य कथं भाष्यकारः न केवलम् उपनिषदः किन्तु संहिता ब्राह्मण आरण्यक सर्वान् मंत्रानपि एवं सूक्ष्मदृष्ट्या असकृत् पठितवन्तः। असकृत् कतिवारं पठितम् ओ न जाने, अन्ते वेदान्तदृष्ट्या वेदमन्त्राणां पठनं। पश्य भाष्यकारैः शङ्कराचार्यैः सामान्येन वेदमन्त्राणां पठनकाले कर्मकाण्डदृष्ट्या पठन्ति, किन्तु तत्र भाष्यकारः वेदमन्त्रपाठं जानन्ति, तस्य व्याकरणादि अर्थं जानन्ति। तत्र व्याकरण पाणिनीय व्याकरणज्ञानं सम्यक् अस्ति, महाभाष्यज्ञानमपि अस्ति। अत एव व्याकरणज्ञानं सम्यक् पठन्ति। ಅಂದರೆ व्याकरणज्ञान समेतम् एकैकशब्दस्य अर्थं जानन्ति। द्वितीयश्च तत्र कर्मकाण्डे प्रयोगः, कस्मिन् कर्मकाण्डे कथं प्रयोगः इति तत् प्रयोगसन्दर्भानुगुण्येनापि अर्थं वदन्ति। पुनः वेदान्तदृष्ट्यापि तान् मन्त्रान् वेदान्तपठनकाले तद् विस्मृत्य पठामः। पुरुषसूक्तेपि केचन वेदान्तोपयोगि मन्त्राः सन्ति, किन्तु ताम् उदाहरणं त्यज तां चिन्तनं वा क्रियते अस्माभिः। धाता पुरस्ताद्यमुदा जहारात् शक्रप्रविद्वान् पदिशश्चतस्रः तमेवं विद्वान् अमृत इव भवति। ಅದನ್ನು ತಿಳ್ಕೊಂಡೆ ತಾಂ ವಿದ್ವಾನ್ तम एकं विदित्वा एव तमेवं विद्वान् अमृत इह भवति। इहैव अमृतत्वं प्राप्नोति, न तु मरणानन्तरं। तमेवं विद्वान् अमृत इह भवति, इहैव अमृतो भवति, इहैव ब्रह्म प्राप्नोति, न तु मरणानन्तरं। साक्षात् जीवन्मुक्तिवाक्यमुच्यते। तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते जनाय। ಅಂದರೆ तत् ब्रह्म प्राप्तये तत् ब्रह्म वेदनं विहाय अन्यत् मार्गं नास्ति, ज्ञानमात्रेण प्राप्यते। एवं एतादृशमन्त्राः संहितायामपि सन्ति, किन्तु वेदान्तपठनकाले संहितामन्त्रान् वेदान्तदृष्ट्या मननं बहवो न कुर्वन्ति। भाष्यकारैः कृतं पश्य, भाष्यकारस्य विचारः ಅಂದರೆ वेदान्तपठनकाले अपि संहितामन्त्रेषु अपि तेन किं भवति, वेदमन्त्राः पुनः पठनीयाः भवन्ति। वेदान्तपठनानन्तरं मननकाले वेदान्तदृष्ट्या वेदमन्त्राः पठितव्याः भवन्ति। तथापि कृतम् असकृत् कृतमिति। अत एव भाष्यकारस्य जीवने कथम् एतत् सर्वम् अध्ययनं कृतमिति तत् जीवने नास्त्येव। जीवने भाष्यविषयाः तत्र गताः, परकायप्रवेशादिकं कृतं, मण्डनमिश्रैः सह चर्चा कृता इत्यादिकमेव अस्ति, किन्तु एतत् सूक्ष्मतया तस्य अध्ययनं विचारः एतत् सूक्ष्मतया भाष्ये एव अस्ति। एतत् सर्वं न कृतं केनचित्। ಅಂದರೆ इंटर्नल एविडेन्स ಅಂದರೆ ಆಂತರಿಕ ಸಾಕ್ಷ್ಯಾಧಾರೇಣ, ಆಂತರಿಕ ಅಂದರೆ ಭಾಷ್ಯೇಷು ವಿದ್ಯಮಾನೇನ
वाक्यानाम् आधारेण भाष्यकारस्य मनः, तेषां ज्ञानं, तेषां चिन्तनं, तेषां स्वभावः एतन्निश्चेतव्यः. भाष्यकार's character, thinking, स्वभाव should be decided from the based upon internal evidence. एतादृश बयोग्रफी अपेक्षितः अल्लवे. एतत् न केनचित् निराकर्तुं शक्यते. एतत् कुत इति चेत् तस्य आधारभूतं भाष्यवाक्यानि सर्वत्र उपलभ्यन्ते. डेटा अवेलेबल अत्रैव अस्ति. एतदाश्रित्य यदि भाष्यकारस्य जीवनं, तस्य चिन्तनम् एतत् सर्वं निश्चीयते चेत् स्पष्टम् अवगम्यते भाष्यकारस्य इंटेलेक्चुअल बयोग्रफी. एकंद्रे महतां बाह्यजीवनापेक्षया बौद्धिकजीवनमेव प्राधान्यं वहति. भाष्यकारस्य बौद्धिकजीवनम् इंटेलेक्चुअल बयोग्रफी इति बौद्धिकजीवनकथा. अल्लवे एवं कर्तुं शक्यते. ओके. एको देवः सर्वभूतेषु गूढ. अयं मन्त्रस्तु श्वेताश्वतरीयः, अत एव सर्वेपि जानन्ति. एको देवः सर्वभूतेषु गूढः, सर्वव्यापी सर्वभूतान्तरात्मा, सर्वभूतेषु गूढः किन्तु स्वयम् एक एव. सी ते मन्यन्ते फॉर अस गॉड इज वन एंदु इति अब्रह्ममतीयाः वदन्ति. अस्मज्जनाः अपि अस्माकमपि एकः एव देवः इति साधनाय प्रयतन्ते अस्मदीयाः. अंद्रे तेषां ग्रन्थमेव प्रमाणं मत्वा अस्मत् शास्त्राणि तेषां ग्रन्थानुगुण्येन व्याख्यानाय प्रयतन्ते, व्याख्यातुं प्रयतन्ते. किन्तु यत्र यत्र एकत्वम् उच्यते अस्मत् शास्त्रेषु सर्वजीवेषु एकत्वम् उच्यते, सर्वब्रह्माण्डे एकत्वम् उच्यते. अद्वितीय रूप एकत्वं न तु जगतः अतिरिक्त एष एकः. तेषां गाड् इति जगतः अतिरिक्तो एकः, जीवादतिरिक्तो एकः. नानात्वमस्ति तथापि एकः. पश्य, नानात्वमस्ति तथापि स एकः एव ईश्वरः. अस्माकम् एकत्वं न तथा. सर्वजगदपि ईश्वरः, सर्वपञ्चभूतानि अपि ईश्वरः, सर्वे जीवापि ईश्वरः. अद्वैतरूपेण एकत्वम् अस्माकम्. इदु पक्ककिट्टु एकत्वम् इत्युक्ते इस्लां एकत्ववत् एकत्वम् इति वदन्ति. अस्मज्जनानां पाण्डित्यं एल्लि होयितो नोडु. बट दीस् फेलोस् से दट् दे आर् इंडियन इंडालजिस्ट. इंडियन इंडालजिस्ट शुड बी एन्नंटे निर्लज्जाः सन्ति बहवो निर्लज्जाः एव. एकंटे वैदेशिकान् किमुच्यते अन्धानुकरणाः भवन्ति. चक्षुर्निमील्य अनुकरन्ति. अल्लवे. यत्र यत्र एकः एकः अस्ति अस्मत् शब्दः. पश्य, यत्र एकः एकः अस्ति यत्र यत्र स सर्वजीवेषु आत्मा एकः, सर्वजगति आत्मा एकः. अद्वैत रूप एकः एव सर्वत्र अस्ति. एतद् विहाय ते एक इत्युक्ते गाड् इति एकः. जगत् पृथक्, जीवाः पृथक्, किन्तु गाड् मात्र एकः इति अब्रहं मतस्य अर्थमेव सर्वत्र वेदेषु द्रष्टुमिच्छन्ति, उपनिषत्सु. अस्मदीयापि तथैव कुर्वन्ति. ಅಂದರೆ ಇವರ ಬುದ್ಧಿ ಬೈಬಲ್ ಜ್ಞಾನಂ ಅಧಿಕಮಸ್ತಿ ಅಸ್ಮತ್ ಶಾಸ್ತ್ರ ಜ್ಞಾನಾಪೇಕ್ಷೆಯ. ಅದೇ ಅಲ್ಲವೇ? ಇಲ್ಲಿ ನೋಡು, ಏಕ ಅಂದರೆ ಕಥಂ ಭವತಿ? ಏಕೋ ದೇವಃ ಬಹುಧಾ ಸನ್ನಿವಿಷ್ಟಃ. ಬಹುಧಾ ಅಂದರೆ ಅನ್ಕೊಳ್ತಾರೆ ಒನ್ ಗಾಡ್ ಈಸ್ ವರ್ಷಿಪ್ಡ್ ಎಸ್ ಮೆನಿ ಗಾಡ್ ನಾ. ಬಹುಧಾ ಇತ್ಯುಕ್ತೆ ಸರ್ವಜೀವೇಷು ಸರ್ವಪಂಚಭೂತೇಷು ಸರ್ವನಾಮರೂಪೇಷು ಏಕ ಏವ ಪ್ರವಿಷ್ಟಃ. ಏಕಸ್ಸನ್ ಬಹುಧಾ ವಿಚಾರಃ. ಏಕ ಏವ ಅನೇಕ ಜೀವರೂಪೇಣ ಅನೇಕ ಜೀವೇಷು ಅಂದರೆ ಅನೇಕ ಉಪಾದಿಷು. त्वमेकोसि बहून् अनुप्रविष्टः. एको देवः सर्वभूतेषु गूढः. स्पष्टं ब्रूते. सर्वभूतेषु गूढः, सर्वव्यापी पुनरप्युच्यते. तेषाम् ईश्वरः सर्वव्यापी भवति किं? सर्वव्यापी न, स्वर्गे एव तिष्ठति, स्वर्गैकदेशे तिष्ठति, सर्वभूतेषु नास्ति. सर्वव्यापी अत्र उच्यते. जगति जगति सर्वत्र व्याप्नोति, सर्वजीवेषु अन्तरात्मतया तिष्ठति, सर्वभूतान्तरात्मा. पश्य, एतादृश ईश्वरः अब्रह्मतेषु अस्ति किम्?
तर्हि कथंचित् साम्यं व्यवस्थाप्य हर्षितुमिच्छन्ति एते। कथंचित् साम्यं व्यवस्थाप्य हृष्टुमिच्छन्ति अस्मदीयाः। नास्ति विवेकः। अस्मदीयानाम् अर्थकरणे हर्षणे नास्ति विवेकः। अस्तु, ओके, सो विषयः समाप्तः। अन्वे जीव अनेकत्वं दृष्ट्वा आत्म अनेकत्वं निश्चेतुं शक्यते इति आक्षेपकः। सिद्धान्ती ब्रूते जीव अनेकत्वमेव नास्ति, एक एव अनेकरूपेण भाति औपाधिकतया। औपाधिकभेद एव आत्मनः एकत्वमेव अस्ति। औपाधिकभेदः जीवापि अनेके न सन्ति, तत्तत् इन्द्रियदेहापेक्षया भाति। यथा अनेकदर्पणेषु एकमेव मुखम् अनेकदर्पणेषु अनेकमुखवद् भाति, किन्तु सर्वेषु प्रतिबिम्बेषु एकमेव मुखम्। तथैव अन्यम् उदाहरणं ददामि, अन्यं दृष्टान्तं ददामि। एक एव सूर्यः अनेकजलभागेषु अनेकसूर्यवद् भाति, किन्तु सूर्यः एक एव। तथा जीवानाम् अनेकत्वमेव औपाधिकं कल्पितं, वस्तुतः आत्मा एकः। पश्य ಇದು ಬಿಟ್ಟು ಏನೇನೋ ಮಾತಾಡ್ತಾರೆ. ಏಕೆಂದರೆ ಸಾಂಪ್ರದಾಯಿಕ ಅಧ್ಯಯನಂ ಲುಪ್ತಂ. ಅಸ್ಮದೀಯಾಹ ವೈದೇಶಿಕ ನೋಡಿ, ವೈದೇಶಿಕರು ಇಷ್ಟಿಷ್ಟು ಹೇಳಿದ್ದನ್ನು ಇಂಡಾಲಜಿಸ್ಟು ಪಕ್ಷಾನ್ ಪೂರ್ವಪಕ್ಷೀಕೃತ್ಯ ನಿರಸಿತವ್ಯಮಾಸೀತ್. ನ ನಿರಸಿತಂ, ಕ್ವಚಿದೇವ ಕೃತಂ, ಕಿಂತು ಬಹು ವಿರಳ ಏವ. अस्मदीयाः तान्येव प्रमाणत्वेन मन्यन्ते, बहुत्र भाष्यकारमेव परित्यज्य निरस्य इंडालजी जनानेव अनुसरन्ति। वयं तत्सिद्धान्तिनः, ते पूर्वपक्षाः, तेषां सम्प्रदायो नास्ति। संस्कृतज्ञानमपि न तथा यथा अस्मदीयानां संप्रदायो नास्ति। तथापि ते अर्थं कुर्वन्ति। केचन एवं मन्यन्ते, ते फैनाटिक् शंकर, ही डजंट नो, सो वयमेव तस्य अर्थं तस्यापेक्षया वयमेव साधुतरं व्याख्यातुं शक्नुमः इति। वयमेव उपनिषदर्थान् कल्पयितुं शक्नुमः साधुतरं, तदपेक्षया वयमेव साधुतरं व्याख्यातुं शक्नुमः इति पंडितं मन्यन्ते। आत्मानं पंडितमेव मन्यन्ते। अस्तु, पंडितं मन्याः एते। प्रवेशानन्तरम् आत्मनः संसारित्वम् अनन्तरविषयः। प्रवेशविषयो अभूत्। ಏನಾಯ್ತಪ್ಪ, ಬಹು ನಾನು ಪ್ರವಿಷ್ಟ ಬಹು ನಾನು ಈಗ ಹೊಂದುತ್ತೆ. ओके, सो अत्र आक्षेपः, प्रवेशः उपपद्यते नोपपद्यते इति तिष्ठतु तावत्, किन्तु प्रविष्टानां संसारित्वं एतदपि अभूत् इति मन्ये। ಸ್ವಲ್ಪ ಮಟ್ಟಿಗೆ ಇದು ಹೇಳಿದ್ದೀವಲ್ಲ. ओके, सो प्रत्यक्ष ओके, केवलं पठामि, व्याख्यानं तु ह्यः एव कृतम्, एवं किल। किमुच्यते, प्रवेशः उपपद्यते नोपपद्यते इति तिष्ठतु तावत्, किन्तु प्रविष्टानां संसारित्वात् तदनन्यत्वाच्च परस्य। अत्र पश्य, सी अनन्यत्वं नावगच्छति अयम्। जीवानाम् ईश्वरेण अनन्यत्वमुक्ते कथम् अवगन्तव्यं?
జీవానాం జీవత్వం ఔపాధికం, జీవానాం జీవత్వం ఔపాధికం కింటు స్వరూపే బ్రహ్మణ అనన్యత్వం, స్వరూపే బ్రహ్మణ అనన్యత్వం విజ్ఞాయ జీవే జీవే యాని లక్షణాని బ్రహ్మతో విలక్షణాని దృశ్యంతే తాని ఉపాధికృతాని అత ఏవ కల్పితాని ఇది అవగంతవ్యం ఆసీత్. కింటు తద్ అనవగమ్య అయం మన్యతే జీవానాం ఈశ్వరేణ అనన్యత్వం ఇత్యుక్తే ఆత్మ ఏవ సంసారీ ఇది బ్రూతే. ఆత్మన ఏవ సంసారిత్వం. పశ్య, సి జీవానాం జీవత్వ నిషేధపూర్వకం బ్రహ్మణ అనన్యత్వం ఉచ్యతే. నతు బ్రహ్మణ బ్రహ్మత్వ నిషేధపూర్వకం జీవైరనన్యత్వం నోచ్యతే. వేద అవగతః. బ్రహ్మత్వం మాధ్వాः ఏతదేవ ఆక్షిపంతి. బ్రహ్మత్వం విహాయ అవిద్యాగ్రస్తో భవతి. బ్రహ్మైవ అవిద్యాగ్రస్తః బ్రహ్మైవ బ్రహ్మాశ్రిత అవిద్యయా గ్రస్తో భవతి. సి కథం తే మన్యంతే. బ్రహ్మైవ బ్రహ్మాశ్రిత అవిద్యయా గ్రస్తో భవతి, సంసారీ భవతి, అనంతరం విజ్ఞాయ చ ఆత్మానం ప్రాప్నోతి. ఏవం తే వ్యాఖ్యానం కుర్వంతి. వయం కదాచిదపి బ్రహ్మత్వం పరిత్యజ్య జీవో అభూదితి న కదాచిత్ అస్మాభిరుచ్యతే. జీవస్య యద్ జీవత్వం దృశ్యతే తత్ కేవలం కల్పితం ఔపాధికం ఆధ్యాసికం. కల్పితం ఔపాధికం ఆధ్యాసికం సర్వేషాం ఏక ఏవ అర్థః. సో అత ఏవ కల్పితత్వాత్ వస్తుతః స బ్రహ్మైవ, పూర్వం బ్రహ్మైవ, అధునాపి బ్రహ్మైవ, స్వస్వరూపే సదా బ్రహ్మైవ అస్తి ఇతి జీవస్య జీవత్వ నిషేధపూర్వకం బ్రహ్మత్వం ఉచ్యతే. జీవస్య జీవానాం జీవత్వ ప్రత్యాఖ్యానపూర్వకం బ్రహ్మత్వం ఉచ్యతే. కింటు తే తద్వాక్యం కథం అవగచ్చంతి? ఏతత్ అవివక్షితమర్థం గృహీత్వా నిందంతి అస్మాన్. అత్ర దోషః కః? అవివక్షిత అర్థం గృహీత్వా నిందంతి, దోషం ప్రదర్శయంతి. అద్వైత సిద్ధాంతే జీవస్య జీవభావం పరిత్యజ్య బ్రహ్మత్వం ఉపదిశ్యతే, నతు బ్రహ్మస్య బ్రహ్మత్వం విలోప్య బ్రహ్మత్వం నష్ట్వా జీవభావం ప్రాప్నోతి సంసారీ భవతి ఇతి నోచ్యతే. బ్రహ్మ కదాచిత్ బ్రహ్మత్వం న జహాతి, జీవః కదాచిన్న భవతి. బ్రహ్మ సదా బ్రహ్మైవ తిష్టతి, సంసారీ కదాపి న భవతి. బ్రహ్మణః సంసారిత్వం నాస్తి, అవిద్యయా అభిభూతత్వమపి నాస్తి. అవిద్యా బ్రహ్మాణం న నిగృహ్ణాతి. అవిద్యాగ్రస్తో బ్రహ్మ న భవతి. అవిద్యాగ్రస్త ఇవ యో భాతి తస్య అవిద్యాగ్రస్తం త్యాజయిత్వా నిషిధ్య బ్రహ్మత్వం ఉపదిశ్యతే. జలే పతితస్య ఉద్ధరణం క్రియతే, నతు భూమిస్థస్య జలే పాత్యతే. నహి భూమిస్థః జలే న పాత్యతే, భూమిస్థః జలే న పాత్యతే, జలే పతితం ఉద్ధరతి. ఉపాధిగ్రస్తం జీవం ఉపాధిం విహాయ ఉపాధిం ತ್ಯಾಜಯಿತ್ವಾ ಬ್ರಹ್ಮತ್ವಂ ಉಪದಿಶ್ಯತೆ. ನತು ಇದಕ್ಕೇನು ಮಾಡ್ತಾರೆ? ಅವಿವಕ್ಷಿತ ತಾತ್ಪರ್ಯಂ ಗೃಹೀತ್ವಾ ಓ ತೇನ ಕಿಂ ಸಿದ್ಧ್ಯತಿ ಬ್ರಹ್ಮೈವ ಜೀವ ಅಭೂತ್ ಖಲು ಇತಿ ಮನ್ಯಂತೆ. ತರ್ಹಿ ಬ್ರಹ್ಮ ಕಥಂ ಜೀವ ಅಭೂತ್ ಇತಿ ಪೃಚ್ಛಂತಿ. ಅಂದರೆ ಜೀವ ಅವಿದ್ಯಾಗ್ರಸ್ತಃ ಇತಿ ಅವಿದ್ಯಾಂ ಪರಿತ್ಯಾಜಯಿತ್ವಾ ಅವಿದ್ಯಾಂ ಪರಿತ್ಯಾಜಯ್ಯ ಬ್ರಹ್ಮತ್ವಂ ಉಪದಿಶ್ಯತೆ ಚೇತ್ ಬ್ರಹ್ಮ ಕದಾಚಿತ್ ಜೀವ ಅಭೂತ್ ಅವಿದ್ಯಾಗ್ರಸ್ತಃ. ತರ್ಹಿ ಬ್ರಹ್ಮ ಕದಾ ಅವಿದ್ಯಾಗ್ರಸ್ತೋ ಅಭೂತ್, ಕದಾ ಜೀವ ಅಭೂತ್? ತದ್ ಅವಿವಕ್ಷಿತಂ. ತೇ ಮನ್ಯಂತೆ ತದೇವ ಸ ಏವ ಅರ್ಥಃ ವಿವಕ್ಷಿತಃ. ಅಲ್ಲವೇ? ಅವರಿಗೆ ಸ ರೋಗಗ್ರಸ್ತಃ ಇತಿ
रोगग्रस्तः इति वैद्यं प्रापत् वैद्यः तं रोगनिवारणपूर्वकं रोगनाशपूर्वकं अथवा औषधप्रदानपूर्वकं रोगं नाशयति इत्युक्ते अस्य तात्पर्यमिदं स डाक्टर् एव स वैद्यः एव तस्य रोगीं चकार एवं निश्चेतुं शक्यते। प्राप्तं रोगिणः चिकित्सां कृत्वा रोगमुपशमयति। प्राप्तस्य रोगिणः रोगमुपशमयति वैद्यः चिकित्सया, किन्तु अनेन एतन्न सिद्ध्यति स वैद्यः एव आदौ रोगं चकार अधुना रोगमपनयति इति। स वैद्यः एव रोगं चकार इति निश्चेतुं शक्यते तादृशतात्पर्यं। तथा अविद्यानाशपूर्वकं जीवस्य ब्रह्मत्वम् उपदिश्यते इत्युक्ते ब्रह्मैव विद्यया जीवो अभूत् इति। ब्रह्मदृष्ट्या जीवत्वं नास्ति, ब्रह्मदृष्ट्या जीवत्वं नास्ति, न कदाचित् जीवो अभूत्। ब्रह्मदृष्ट्या अविद्यैव नास्ति, ब्रह्मदृष्ट्या अविद्यैव नास्ति। अविद्या नास्ति, जीवत्वं नास्ति, संसारो नास्ति। एतन्नावगच्छन्ति। ಏಕೆಂದರೆ ನಾವು ಹೇಳಿದ್ದನ್ನು ಅನ್ಯಥಾ ಗೃಹೀತ್ವ ಅಂದರೆ ಅವಿವಕ್ಷಿತಂ ಅರ್ಥಂ ಕಲ್ಪಯಿತ್ವ ನಿಂದಂತಿ ಅಸ್ಮಾನ್. ಅತಯೇವ ಅರ್ಥನಿಶ್ಚಯಕರಣೆ ವಿವೇಕಃ ಅಪೇಕ್ಷಿತಃ. ಯಾವದ್ ವಿವಕ್ಷತೆ ತಾವದೇವ ಗ್ರಾಹ್ಯಃ, ಅವಿವಕ್ಷಿತೋ ಅರ್ಥಃ ನ ಗ್ರಾಹ್ಯಃ. ಅವಿವಕ್ಷಿತೆ ಗೃಹೀತೆ ಸರ್ವಸ್ಯ ವಾಕ್ಯಸ್ಯ ಸರ್ವೋಪಿ ಅರ್ಥೋ ಭವತಿ ಅಲ್ಲವೇ? सर्ववाक्यस्य सर्वः अर्थः ग्रहीतुं शक्यते। येषु दिनेषु तथैव भवति विवेकानन्दसदृशानां। बैबल् वाक्येषु अद्वैतं पश्यन्ति, वेदान्तं पश्यन्ति अल्लवे? बैबल् वाक्ये वेदान्तं पश्यन्ति, अवस्थात्रय विवेकं, सुषुप्तौ ब्रह्मस्वरूपं। कृष्णस्वामी अय्यर् सुषुप्तौ ब्रह्मस्वरूपमस्ति इति बैबल् वाक्यमुदाहृत्य साधयति। इदेल्ल विवेकानन्दस्य अनुग्रह एव। यदा बैबल् वाक्ये चेत् अतः न्यूस् पेपर् वाक्ये अपि वृत्तपत्रवाक्ये अपि वेदान्तं द्रष्टुं शक्यते। बैबल् कुतः? बैबल् एव कृतः। वृत्तपत्रवाक्ये अपि वेदान्तं पश्यामः। शक्यते किं तथा? हागादरे सर्वस्य वाक्यस्य सर्वो अर्थः ಒಂದೇ ಪುಸ್ತಕ ಸಾಕು. ಈಗ ಅದರಲ್ಲಿ ಸರ್ವಶಾಸ್ತ್ರಾಣಿ ಏಕಸ್ಮಿನ್ನೇವ ವಿದ್ಯಂತೆ. ಹೀಗೆ ಆಗುತ್ತದೆ. ಅತಯೇವ ಅತ್ರ ಪಶ್ಯ ಪ್ರವಿಷ್ಟಾನಾಂ ಸಂಸಾರಿತ್ವಾತ್ ತದ್ ಅನನ್ಯತ್ವಾತ್. ಅನನ್ಯತ್ವಂ ಕಥಂ ಅನ್ಯಥಾ ಗೃಹೀತಂ. ಅನನ್ಯತ್ವಮತ್ರ ಉಪದಿಷ್ಟಂ ಪೂರ್ವಪಕ್ಷಿ ಅನ್ಯಥಾ ಗೃಹೀತ್ವಾ ವಿವಕ್ಷಿತಾರ್ಥಂ ಗೃಹಾಣ ಅವಿವಕ್ಷಿತಂ ಮಾ ಗೃಹಾಣ ಬಹುಭಿಃ ರೇವಂ ಕ್ರಿಯತೆ. ಏತತಹಂ ಪುನಃ ಪುನಃ ಅವಧಾರಣಪೂರ್ವಕಂ ವದಾಮಿ. ಕುತ ಇತಿ ಚೇತ್ ಬಹುಭಿಃ ಏವಮೇವ ಕ್ರಿಯತೆ ಅಂದರೆ ಟೇಕಿಂಗ್ ಅನ್ಇಂಟೆಂಡೆಡ್ ಮೀನಿಂಗ್ ಅಂಡ್ ಅಕ್ಯೂಸಿಂಗ್. कोर्ट मध्ये एवमेव क्रियते. कोर्ट मध्ये प्राड् विवाकाः इत्युक्ते वादिनः, न्यायवादिनः, आधुनिकभाषायां न्यायवादिनः. न्यायवादिभिः तेन उक्तस्य वाक्यस्य न केवलं न्यायवादिनः, राजकारिण्योपि तथैव. कस्यश्च प्रतिपक्षवादिनः वाक्यस्य अर्थम अन्यथा गृहीत्वा ಅಂದರೆ ಅವಿವಕ್ಷಿತಾರ್ಥಂ ಗೃಹೀತ್ವಾ ನಿಂದತಿ. ಸರ್ವೋಪಿ ಅವಿವಕ್ಷಿತಾರ್ಥಂ ಗೃಹೀತ್ವಾ ನಿಂದತಿ ಚೇತ್ ಅಂತತೋ ಗತ್ವಾ ಕೋ ಭವತಿ. ಪಂಡಿತಸಭಾಯಾಂ ತಥಾ ಕ್ರಿಯತೆ ಚೇತ್ ಸ ವಿತಂಡವಾದಃ ಉಚ್ಯತೆ. ವಿತಂಡವಾದಃ ಇತ್ಯುಕ್ತೆ ಅಂಬೇಡ್ಕರ್ ಇತ್ಯನೇನಾಪಿ ಬಹೂನ್ ವಾಕ್ಯಾನಿ ತಥೈವ ಚಕಾರ. अविवक्षितार्थं गृहीत्वा निन्दति. तस्य ग्रन्थरचनमपि सर्वमपि तथैव. अस्मदीयाः तस्य ऋषिं चक्रुः. अस्मदीयाः तस्य मेधावी, वेरी इंटेलिजेंट, वेरी ग्रेट स्कॉलर
बहूनि तत्र बहवोपि विषयाः अविवक्षितार्थाः एव। यत्र यत्र अविवक्षितार्थः गृहीतः तत्र विशेषेण अध्ययनं कार्यं। मरि पण्डिताः किं कुर्वन्ति? अस्मत् वेदशास्त्राणि इंडालजिस्ट इंग्लिश अनुवादं गृहीत्वा इंडालजिस्ट अनुवादं गृहीत्वा स्मृतीनां वेदवाक्यानां उपनिषत् वाक्यानि नायान्ति, वेदवाक्यानां स्मृतिवाक्यानां पुराणवाक्यानां रामायणादि वाक्यानाम् एवम् अर्थं गृहीत्वा करोति, अविवक्षितार्थं गृहीत्वा निन्दति। मनुस्मृतेरपि तथैव, मनुस्मृतेरपि अविवक्षितार्थं गृहीत्वा निन्दति। ಅಂದರೆ ಬ್ರಹ್ಮಚಾರಿ ಉದಾहरणं वदामि, एकम् उदाहरणं। ब्रह्मचारी दण्डं गृह्णाति, तं दण्डं लौकिकव्यवहारे इत्युक्ते किमुच्यते कुत्रचित् व्यवहारकाले विहरणकाले येषु दिनेषु दण्डं पवित्रमिति मत्वा पूजावत् कुर्वन्ति। किन्तु पूर्वकाले सन्यासीदण्डो वा ब्रह्मचारीदण्डो वा विहरणार्थं भूमौ विहरणकाले दूरं देशं गच्छति चेत्, चलन् गच्छति, पद्भ्यां गच्छति चेत् क्लेशः अनुभवति। अत एव दण्डे सति तत् सुखेन चलितुं शक्यते इति दण्डप्रयोगः। कदाचित् नदीतरणकाले सन्यासी एकः एव गच्छति, विहरति। यदि गृहस्थः एकः न गच्छेत् इति नियमः। कदाचित् सर्पः आयाति, कदाचित् जले निमग्नश्चेत् कश्चन अन्यः अस्ति चेत् अन्यः सहायं करोति। एकलः गच्छति चेत् सहायकं विना जले मग्नश्चेत् म्रियते, सः मृतो भवति। किन्तु नदीतरणकाले कदाचित् मध्ये नद्याः कियदस्ति गाम्भीर्यं कथं ज्ञायते? दण्डेन ज्ञायते। पदस्थापनात् पूर्वं कियत् गाम्भीर्यमस्ति। कदाचित् किं भवति, जलमध्ये अकस्मात् गम्भीरं भवति। अकस्मात् गम्भीरे सति तत्र पदे निक्षिप्ते सति पतित्वा जले पतित्वा म्रियते। अत एव नदीतरणकाले अथवा सर्पादि अथवा कुक्कुरादि इत्युक्ते श्वानादि यदा आयान्ति तदा दण्डः उपयुज्यते। केवलं लौकिकव्यवहारार्थं दण्डः ब्रह्मचारिणां। तथैव सन्यासिनामपि पूर्वकाले दण्डः तथैव आसीत्। अनन्तरकाले तस्य किमुच्यते मुद्राधारणं, किमुच्यते यज्ञोपवीतेन संयोजनं, मुद्राधारणं, तस्य तर्पणादि कृते सति तत् पूजाविषयो भवति। पूजा देवतारूपं भवति। देवतारूपं चेत् भूमौ स्थापयितुं न शक्यते, अन्नेन स्प्रष्टुं न शक्यते, चण्डालस्पर्शेण दोषो भवति इत्यादिकं। कुतः? देवतामूर्तिरभूत् दण्डः देवतामूर्तिरित्युक्ते क्लेशो भवति। स देवतामूर्तिं गृहीत्वा सर्वत्र गच्छति चेत् येषु दिनेषु किमुच्यते पट्टयान, रेलयानादि अथवा विमानयाने कथं क्लेशो भवति? देवतामूर्तिं गृहीत्वा गन्तुं शक्यते? स देवतामूर्तिर्भवति। पूर्वकाले ग्रन्थेषु, स्मृतिग्रन्थेषु देवतामूर्तिर्नासीत्, केवलं व्यवहाराय उपयोगी आसीत् दण्डः। ಹೀಗೆ ಅನಂತರಕಾಲೆ किं कुर्वन्ति पश्य। अस्तु, मनुस्मृतौ तत्रोक्तं स दण्डः केवलं लौकिकव्यवहाराय उपयुञ्जीत, किन्तु अन्यस्य मनुष्यान् ताडयितुं ब्राह्मणान् ताडयितुं नोपयुञ्जीत ಎಂದು ಹೇಳಿದ್ದಾರೆ। ಬ್ರಾಹ್ಮಣಾನಾಂ ತಾಡನೆ ಅಥವಾ ಅಂತ ಗುರುಕುಲೆ ಅನ್ಯ ಬ್ರಹ್ಮಚಾರಿ ಸಹ ವಸತಿ ಖಲು, అంటే పూజ్యానాం తాడనే తర్జనేవ तं दण्डं नोपयुञ्जीत, केवलं व्यवहारार्थम् उपयुञ्जीत इत्युक्ते। अत एव पूर्वकाले अहं ग्रामे जातः,
ग्रामे ये किं भवन्ति सेवकाः शूद्रचण्डालादयो भवन्ति ते अपि दण्डसमेताः आगच्छन्ति स्म। अहं बहून् अपश्यम्, ते दण्डसमेतमेव सर्वदा चलन्ति। न युवकाः अपि, युवानोपि दण्डसमेताः आयान्ति, दण्डसमेताः चलन्ति। अस्मान् द्रष्टुम् आगतेपि दण्डं तत्र त्यक्त्वा नमस्कारं कृत्वा पुनर्दण्डं गृहीत्वा तत्र उपविशति। सदा दण्डसमेताः एव भवन्ति ते। कुत इति चेत् तत्र गते सति कण्टकानि आयान्ति मार्गे कण्टकः अस्ति चेत् किं कार्यं? कण्टकस्य अपनयनाय दण्डः उपयुज्यते। अत एव ग्रामे बहुत्र दण्डस्य उपयोगो भवति। विवेकानन्दोपि तस्य परिव्राजनकाले दण्डः उपायुञ्जत ಹೇಳಬಹುದು, अयुञ्जत। तथा हिमालयस्य आरोहणकालेपि येषु दिनेषु सर्वेपि दण्डम् उपयुञ्जन्ते। हिमालयस्य पर्वतारोहणकाले तत्र दण्डाः लभ्यन्ते तत्र प्रमुखतया कुत्र केदारनाथस्य पद्भ्यां ये आरोहन्ति पर्वतं ते दण्डसहायाः एव गच्छन्ति। तत्र दण्डाः लभ्यन्ते। केदारनाथतः दृष्टः त्वया? ओके, कदाचित् द्रष्टव्यं बद्री केदारादिकं। तत्र दण्डसहाय्येनैव गच्छन्ति। सो दण्डसहायः सर्वत्र हिन्दूधर्मे अस्ति। अत एव ब्रह्मचारिणः दण्डधार्यः, सन्यासिनोपि दण्डधार्यः। पूर्वकाले तथा आसीत्। मनुः एवं दण्डः व्यवहारोपयोगी भवेत्, किन्तु अन्यब्राह्मणस्य, ब्राह्मण इत्युक्ते पूज्यानाम्, अन्यपूज्यानां ताडने वा तस्य तर्जने वा नोपयुञ्जेत इत्युक्तम्। ಈಗ ಅವರೇನು ಹೇಳ್ತಾರೋ ಗೊತ್ತಾ? ಈಗ ಈ ಆಧುನಿಕ ಟ್ರಾನ್ಸ್ಲೇಟರ್, ಯು ಶುಡ್ ನಾಟ್ ಶೋ ಯುವರ್ ದಂಡ ಟು ಬ್ರಾಹ್ಮಣಾಸ್ ಅಂಡ್ ಥ್ರೆಟನ್ ದೆಮ್. ಅಂದರೆ he says that you should not threaten the brahmanas. See how much brahmanas are ahankari. ನಮ್ಮನ್ನು ಥ್ರೆಟನ್ ಮಾಡಬಾರದು ದಂಡದಿಂದ ಎಂದು ಬರ್ಕೊಂಡರು. ಬ್ರಾಹ್ಮಣಾಃ ನ ತರ್ಜಯಿತವ್ಯಾಃ ಎಂದು ಬ್ರಾಹ್ಮಣರನ್ನು ತನ್ನ ಅಹಂಕಾರ ನೋಡಿ ಬ್ರಾಹ್ಮಣರನ್ನು ಹೆದರಿಸಬಾರದು ಎಂದು ಬರ್ಕೊಂಡರು ಎಂದು. ಇದೇನಪ್ಪ ಅಲ್ಲಿ ಏನು ಹೇಳ್ತಾ ಇದ್ದಾರೆ, ಇವರು ಏನು ಅರ್ಥ ಮಾಡ್ತಾನೆ ಈ ಅಂಬೇಡ್ಕರ್ ಆದಿಗಳು? ತತ್ರ ಕಿಮುಚ್ಯತೆ ಏತೆ ಕಿಮರ್ಥಂ ಕುರ್ವಂತಿ. एतत् उदाहरणं यः रात्रौ एव पठितं मया इति स्मरामि। एवं सर्वत्र इव ह्यः मनुस्मृतिपाठः कर्तव्यः आसीत् ह्यः, किन्तु न कृतः। एकन्तु तस्य पठने एव समयो यापितः बहुकालः। अत एव ह्यस्तनपाठो नाभूत्। अद्य वा श्वो वा पुनरपि मनुस्मृतिपाठः कार्यः। न केवलम् अम्बेड्कर्, बहवोपि इंडालजी ग्रन्थान् आश्रित्य आधुनिकजनाः अपि बहून् तत्र अविवक्षितार्थान् गृहीत्वा निन्दन्ति। कदाचित् विवक्षितार्थः स एव, किन्तु तत्र प्रसङ्गमपि न पश्यन्ति। कदाचित् अविवक्षितमर्थं गृह्णन्ति, कदाचित् तत्र प्रसङ्गं न पश्यन्ति। प्राचीनकाले जीवनम् अन्यादृशमासीत्। येषु दिनेषु परस्परसम्बन्धाः, पूज्यपूजकभावाः एते अपि नष्टाः येषु दिनेषु, अल्लवे? मातापितरौ मातृदेवो भव, पितृदेवो भव, पतिर्देवो भव इति स्त्रीणाम् एतदासीत्। तत् देवो भव इत्युक्ते कथमर्थं कुर्वन्ति? पतिः आत्मानं देवं मन्येत इति। पतिः पत्नीम् आज्ञापयेत्, अहं देवः त्वं मनुष्यः इति। पत्नीं मनुष्यवत् पश्येत्, पत्नी तु पतिं देववत् पूजयेदिति एवम् अर्थं कुर्वन्ति। ಅಂದರೆ ಅಹಂ ದೇವಃ ಇತಿ ಅಹಂಕಾರೇಣ ಪತ್ನಿಂ ಆಜ್ಞಾಪಯೇತ್ ಇತಿ. ದಂಡಯೇತ್, ಆಜ್ಞಾಪಯೇತ್, ಪೀಡಯೇತ್. ಕುತಃ ಸ ದೇವಃ ಇತಿ? ದೇವಃ ಇತಿ ಅನ್ಯಾನ್ ಪೀಡಯೇತ್ ಇತಿ ಕುತ್ರ ಅಸ್ತಿ ಅರ್ಥಃ? ಪತಯೇ ಅಯಂ ಉಪದೇಶಃ ಪತ್ನ್ಯೈ ಉಪದಿಶ್ಯತೆ ಅಥವಾ ಪತಿಭ್ಯ ಉಪದಿಶ್ಯತೆ? ಪತ್ನಿ ಧರ್ಮಃ ಉಪದಿಶ್ಯತೆ ಪತಿಂ ದೇವಭಾವೇನ ಪಶ್ಯ ಇತಿ. किन्तु एते कथं कुर्वन्ति? पति आत्मानं मन्येत अहं देवः इति। पति अहं देवः इति मन्येत इति उपदिश्यते किम्? अहमेव देवः, पत्नी मनुष्यः इति एवं मन्येत इति अर्थं कुर्वन्ति। सर्वत्र आधुनिकभाषासु एवमेव सन्ति।
सर्वेपि एवमेव अर्थं कुर्वन्ति. ಈಗ ದಿಸ್ ಈಸ್ ದ ಮಾಡರ್ನ್ ಎಜುಕೇಷನ್. ಮಾಡರ್ನ್ ಎಜುಕೇಷನ್ ಅಂದರೆ ಗುಂಡಾಯಿಸಮ್ ಇಂದ ಅರ್ಥ. ದುಷ್ಟತ್ವಂ ದೌಷ್ಟ್ಯಮೇವ ಅರ್ಥ. ದೌಷ್ಟ್ಯಮೇವ ಆಧುನಿಕ ವಿದ್ಯಾ. ಸರ್ವತ್ರ ಆಲ್ ಇಂಡಾಲಜಿಸ್ಟ್ಗಳೆಲ್ಲ ದೊಡ್ಡ ದೊಡ್ಡ ಯೂನಿವರ್ಸಿಟೀಸ್ ಎಲ್ಲ ಈ ಗುಂಡಾ ವ್ಯಾಖ್ಯಾನವೇ. ದೊಡ್ಡ ದೊಡ್ಡ ಯೂನಿವರ್ಸಿಟೀಸು, ಇಂಟರ್ನ್ಯಾಷನಲ್ ಯೂನಿವರ್ಸಿಟೀಸ್ ಎಲ್ಲ ಈ ಗುಂಡಾ ವ್ಯಾಖ್ಯಾನವೇ. ಭಯಂಕರವಾಗಿ ಹೋಲ್ ಗ್ಲೋಬಲೈಸೇಷನ್ ಆಫ್ ಗುಂಡಾಯಿಸಮ್. మరి ಇದೇ ನಡೆಯುತ್ತಾ ಇದೆ. ಅವಿವಕ್ಷಿತ ಅರ್ಥ ತಗೊಳ್ಳುವುದೇಕೆ? ಈಗ ವಿವೇಕಾನಂದ ಕ್ರಿಯೇಟೆಡ್ ಅನದರ್ ಥಿಂಗ್. ಓಕೆ, ಸಮಯೋ ಜಾತಃ ಅಸ್ತು. ಓಕೆ, ಅವಿವಕ್ಷಿತಂ ಅರ್ಥಂ ನ ಗೃಹ್ಣೀಯಾತ್ ಅಂದರೆ ಅದರಲ್ಲಿ ಇಲ್ಲದ ತಪ್ಪು ವಾಕ್ಯಗಳಲ್ಲಿ, ತಪ್ಪು ವಾಕ್ಯ ಮೇಲೆ, ತಪ್ಪು ವಾಕ್ಯ ಇತ್ಯುಕ್ತೆ ಕಿಮುಚ್ಯತೆ ದುಷ್ಟಾರ್ಥಂ ಅಸುರವಾಕ್ಯೇಷು ಅಂದರೆ ಅಸುರಾರ್ಥಬೋಧಕ ವಾಕ್ಯೇಷು ವೇದಾಂತಾರ್ಥಂ ಪಶ್ಯೇತ್. ಇದೇನಪ್ಪ? ಯತ್ರ ಅವಿದ್ಯಮಾನ ವೇದಮಪಿ ಅತ್ಯರ್ಥಂ ಪಶ್ಯೇತ ತತ್ರ ಅತ್ಯರ್ಥದರ್ಶನಮಪಿ ದೋಷಾಯ ಯತ ದುಷ್ಟಾರ್ಥದರ್ಶನಂ ದೋಷಾಯ. ಅತ್ಯರ್ಥಂ ವಾ ದುಷ್ಟಾರ್ಥಂ ವಾ ಉಭಯಮಪಿ ಅವಿವಕ್ಷಿತಮೇವ. ಅವಿವಕ್ಷಿತಾರ್ಥಃ ಅಂದರೆ ಅಸುರವಾಕ್ಯೇಷು ಬ್ರಹ್ಮಜ್ಞಾನದರ್ಶನಂ. ಸಿ ಬ್ರಹ್ಮಜ್ಞಾನಿ ವಾಕ್ಯೆ ಬ್ರಹ್ಮಜ್ಞಾನಬೋಧಕವಾಕ್ಯೆ ಅಸುರತ್ವದರ್ಶನಂ ಯಥಾ ಅಸುರವಾಕ್ಯೇಷು ಅಪಿ ಬ್ರಹ್ಮಜ್ಞಾನದರ್ಶನಂ ಅವಿವಕ್ಷಿತಮೇವ. ಉಭಯಮಪಿ ಅವಿವಕ್ಷಿತಮೇವ, ಉಭಯಮಪಿ ದೋಷಾಯೈವ. ವಿವೇಕಾನಂದ ಸದೃಶ ಮನ್ಯಂತೆ ತತ್ರ ಅವಿವಕ್ಷಿತಮಪಿ ಉತ್ತಮಾರ್ಥಂ ಪಶ್ಯಾಮಶ್ಚೇತ್ ವಯಂ ತು ಉತ್ತಮಾಃ ಏವ ಭವಾಮಃ ತಾನ್ ಪೂಜ್ಯಾನ್ ಪಶ್ಯಾಮಃ. ಅವಿವಕ್ಷಿತಾರ್ಥಗ್ರಹಣೆ ಪೂಜ್ಯ ಅಯಂ ತು ಸಜ್ಜನೋ ಭವತಿ ಕಿಂ ತಥಾ ಕುರ್ವಂತಿ. ತೇ ಇಸ್ಲಾಂ ಕ್ರಿಸ್ತು ಜನಾಃ ಅಸ್ಮತ್ ವೇದಾಂತೇಷು ಸರ್ವಂ ನೀಚಾರ್ಥಂ ಕಿಮುಚ್ಯತೆ ನೀಚಾರ್ಥಮೇವ ಪಶ್ಯಂತಿ, ದುಷ್ಟಾರ್ಥಮೇವ ಪಶ್ಯಂತಿ. ವಯಂ ಬೈಬಲ್ ಕುರಾನ್ ಗ್ರಂಥೇಷು ನಿಗೂಢತೆಯ ಅತ್ಯುತ್ತಮ ಸಾತ್ವಿಕ ನಿಗೂಢ ದೈವಿಕಾರ್ಥಂ ವಾ ಅಥವಾ ವೇದಾಂತಾರ್ಥಮೇವ ಪಶ್ಯಾಮಃ. ತೇನ ಕಿಂ ಭವತಿ? ಪರಸ್ಪರ ಸಂಬಂಧಃ ಸಾಮರಸ್ಯಪೂರ್ವಕಂ ಭವತಿ, ಪರಸ್ಪರ ಪ್ರೇಮ ಸ್ನೇಹಾದಿಕಂ ವರ್ಧತೆ ಇತಿ. ಏವಂ ವರ್ಧತೆ ಕಿಂ? ಇದು ಏನಪ್ಪ? ಅವಿವಕ್ಷಿತೋ ಅರ್ಥಃ ಉತ್ತಮಾರ್ಥೋ ವಾ ಭವೇತ್ ಅಧಮಾರ್ಥೋ ವಾ ಭವೇತ್ ಅಲ್ಲವೇ? ನಿಕೃಷ್ಟಾರ್ಥೋ ವಾ ಭವೇತ್ ನಿಕೃಷ್ಟ ಅಂದರೆ ಅಪಕೃಷ್ಟ, ನಿಕೃಷ್ಟಾರ್ಥೋ ವಾ ಭವೇತ್ ಉತ್ಕೃಷ್ಟಾರ್ಥೋ ವಾ ಭವೇತ್. ಅವಿವಕ್ಷಿತಾರ್ಥಗ್ರಹಣಂ ದೋಷಾಯೈವ, ಅವಿವಕ್ಷಿತಾರ್ಥಗ್ರಹಣಂ ದೋಷಾಯೈವ. ಸ ಗೃಹೀತಃ ಅರ್ಥಃ ನಿಕೃಷ್ಟೋ ವಾ ಭವೇತ್, ನೀಚ ದುರ್ಗುಣೋ ವಾ ಭವೇತ್, ಸದ್ಗುಣೋ ವಾ ಭವೇತ್. किंतु तस्मिन् वाक्ये अयमर्थः अविवक्षितः. अविवक्षितार्थस्य आरोपणं दोषायैव. रज्जुं सर्पत्वेन मतिः यथा दोषाय तथा तस्य किमपि दण्डत्वेन मतिरपि दोषाय. दण्डत्वेन वा अथवा पुष्पमालात्वेन, अस्तु नाम पुष्पमालात्वेन दर्शनमपि दोषायैव न भवति किं? ते मन्यन्ते सि सर्पदर्शनं तु दुःखाय भयाय भवति, किन्तु पुष्पमालादर्शनं तु आनन्दाय प्रसादाय भवति, मनःप्रसादाय भवति. अत एव पुष्पदर्शनमेव श्रेयान् इति, पुष्पदर्शनमेव श्रेयः इति. उभावपि अविवक्षितार्थदर्शनमेव, उभयमपि अविवक्षितार्थदर्शनमेव. उभावपि दोषाय एव भवतः. अस्तु नाम अद्य समयो समाप्तः. एवम् अविवक्षितार्थाः बहवः सन्ति. आधुनिकजनेषु प्रमुखतया अम्बेड्कर् सदृशजनेषु अविवक्षितार्थाः बहवः सन्ति. तत् प्रसङ्गः प्रसङ्गं पश्येत्, वाक्यस्य विवक्षितार्थं पश्येत्. ते आधुनिकाः अस्मदीयजनाः कथं तस्य प्रतिवचनं ददति, समाधानं कथं कुर्वन्ति? ओ ते संस्कृतं न जानाति स्म, संस्कृतं न जानात्, केवलम् आङ्ग्लग्रन्थान् पठित्वा अर्थं करोति इति. आङ्ग्लभाषा आङ्ग्ला वा संस्कृता वा इति न भेदः, किन्तु विवक्षितार्थो गृहीतो न वा, स तु मुख्यः.
వివక్షితార్థో గృహీతో నవా ప్రసంగో ద్రష్టో నవా ప్రసంగः యుక్తో నవా ఏవం ద్రష్టవ్యం నతు ఆంగ్లానువాదో వా సంస్కృతానువాదో వా నాస్తి భేదः వివక్షితార్థో గృహీతో నవా స ఏవ ద్రష్టవ్యः అవివక్షితార్థः ఏవ బహుత్ర దృశ్యతే అస్తు నామ ఓం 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 శాంతి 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 హరి ఓం శ్రీ గురుభ్యో నమః హరి ఓం తత్సత్ శ్వः అహం ఐ థింక్ ನಾನು ಬೆಂಗಳೂರು ನಗರಂ ಗಮಿಷ್ಯಾಮಿ ಪ್ರಾತಃ ಏವ